अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। आगमात् सिद्धाः साधवो धर्मसाधनम् अर्थप्रत्यायना अभेदे विपरीतास्तु असाधवः। एतावत्पर्यन्तम् अस्माभिः चर्चितं साधूनाम् असाधूनां च अर्थप्रत्यायने अर्थप्रत्यायन अभेदे अपि तत्र किम् अस्ति? आगमात् सिद्धाः शब्दाः साधवः भवन्ति, अतः ते शब्दाः धर्मसाधनं च भवन्ति। विपरीताः शब्दाः असाधवः इति साधूनाम् असाधूनाम् इति तत्र अर्थप्रत्यायन अभेदत्वम् उक्त्वा, परन्तु आगमात् इति व्याकरणागमद्वारा ये शब्दाः प्राप्ताः सन्ति ते साधवः। तेषां किं भवति? तेषां ज्ञानेन तद् धर्मसाधनं भवति। अतः धर्मसाधनं नाम तदपि अस्माभिः उक्तम् अभ्युदयाय मोक्षाय च हेतु भवति इत्यर्थः। ते कीदृशाः शब्दाः? ते साधुशब्दाः। तत्र एवं विषयः अस्ति। आगमानां विषये किञ्चित् प्रतिपादयामि। आगमाः द्विविधाः भवन्ति। तत्र आगमानां दैविध्यं नाम शिष्टागमाः बाह्यागमाश्च। शिष्टागमाः बाह्यागमाश्च इति आगमाः द्विविधाः भवन्ति। शिष्टागमाः इत्युक्ते शिष्टो नाम अनुभवेन वस्तुतत्त्वस्य कारस्थ्येन निश्चयवान् रागादिवशादपि यः न अन्यथावादी यथा मन्वादिः इति भवतां पुस्तके दत्तमस्ति। तत्र एतस्मिन् प्रकरणे अत्र अस्ति आगमाः द्विविधाः। पश्यतु, आगमाः द्विविधाः भवन्ति, शिष्टागमाः बाह्यागमाश्च। तर्हि शिष्टः कः? शिष्टानाम् आगमः शिष्टागमः। तर्हि शिष्टो नाम अनुभवेन वस्तुतत्त्वस्य कार्त्स्येन निश्चितवान् रागादिवशादपि न अन्यथावादी मन्वादयः इति। अनुभवेन सह वस्तुतत्त्वं कार्त्स्येन न पूर्णरूपतया पूर्णेन इत्यर्थः। निश्चयवान् इति वस्तुतत्त्वं पूर्णतः यः जानाति निश्चयवान् सः। अन्यथा सः तत्र कीदृशः अपि अस्ति? रागादिवशादपि यः न अन्यथावादी आप्तः इत्युच्यते। शिष्टः नाम आप्तः। आप्तो नाम कः? रागादिवशादपि यः न अन्यथावादी। रागादिवशात् राग द्वेषादि भिन्न भिन्न कारणेन यद् सत्यम् अस्ति, वस्तुतत्त्वम् अस्ति, ततः अन्यथा यः न वदति सः अन्यथा न अन्यथावादी। अर्थात्
कस्मिन्नपि विपरीतपरिस्थितौ वा भवतु कस्यामपि रागादिवशादपि वा भवतु सः तत्त्वं विहाय न वदति, तत्त्वमेव वदति। तादृशः आप्तः। इत्युक्ते रागद्वेषकारणेन सः सत्यम् असत्यमिति वा असत्यं सत्यमिति वा न करोति, न अन्यथावादी, तत्त्वमेव कथयति। सः शिष्टः आप्तः इति उच्यते। आप्तः आप्तवाक्यं शब्दः इति न्यायशास्त्रे। आप्तस्य वाक्यं शब्दः इति न्यायशास्त्रे। शब्दस्य तर्कसङ्ग्रहादिग्रन्थेषु भवन्तः जानन्ति शब्दो नाम किमस्ति। शब्दप्रमाणम् इति अस्ति, तत्र प्रत्यक्षानुमान उपमान शब्दः इति चतुर्विध प्रमाणानि भवन्ति न्यायसिद्धान्तानुसारं। तर्हि तत्र शब्दः इति अस्ति। तर्हि शब्दः नाम किमिति तत्र पृच्छति चेत् तत्र वदति आप्तवाक्यं शब्दः। आप्तः कः? रागादिवशादपि न अन्यथावादी आप्तः। स एव व्याकरणशास्त्रे वयं शिष्टः इति वदामः। तदेव शिष्टो नाम अनुभवेन वस्तुतत्त्वस्य कार्त्स्येन निश्चयवान् रागादिवशादपि यः न अन्यथावादी सः भवति आप्तः अथवा शिष्टः। तस्माद् आगतः आगमः शिष्टागमः इति उच्यते। शिष्टागमः इति उच्यते। तदेकप्रकारकं भवति। यदा मन्वादिः, मनु इत्यादि मनुस्मृतिः वा भवतु, याज्ञवल्क्यादयः भवन्ति, एते सर्वे किं भवन्ति? ते सर्वे मनुस्मृत्यादयः आगमाः शिष्टागमाः। बाह्याः नाम बाह्यागमाश्च नाम वेदबाह्याः बुद्धादयः तेषाम् आगमाः। बौद्ध जैन इत्यादीनाम् आगमाः भवन्ति। ते वस्तुतः वेदस्य प्राधान्यम् अनङ्गीकुर्वन्ति। तेन कारणेन ते वेदबाह्याः भवन्ति। बुद्धादयः तेषाम् आगमाः बुद्धाद्य आगमाः। तत्र शिष्टागमानामेव धर्मे प्रामाण्यं, न तु बाह्य आगमानाम् इत्येतत् सूचयितुम् उक्तं शिष्टेभ्यः आगमाः। एतत् दर्शयितुमेव अस्यां कारिकायां यदुक्तं शिष्टेभ्यः आगमाः इति। बाह्येभ्यः आगमाः अत्र विषयः नास्ति। तेन कारणेन आगमस्य विषये अस्माभिः एतत् ज्ञातव्यमस्ति। आगमस्य द्विप्रकारकत्वं, शिष्टागमाः बाह्यागमाः। तर्हि शिष्टागमानामेव अस्माकम् अत्र विवरणं कृतमस्ति, बाह्य आगमानां नास्ति। तत् ज्ञातव्यम् इति एकः विषयः। तत्र तद्दिने मया न प्रतिपादितः समयाभावात्। तद् अद्य वदामि इति अहं तद्दिने उक्तवान् आसम्। एषः विषयः अत्र अद्य मया इदानीं प्रतिपादितः। तर्हि शिष्टेभ्यः आगमाः इति। शिष्टेभ्यः आगमाः इति उक्त्वा अन्यत् सर्वं मया तद्दिने प्रतिपादितम्। एक तत्र किम् अर्थप्रत्यायनाभेदे शिष्टेभ्यः लब्धात् आगमात् सिद्धाः शब्दाः साधवः, अतः धर्मसाधनं च भवति। अनन्तरं विपरीताः शब्दाः असाधवः इत्यपि वयम् उक्त्वा इदानीम् एतं कारिकां वयं समापयामः। इदानीम् अस्माकं 27तमकारिका समाप्ता। इदानीं वयम् अग्रे गच्छामः। तत्र अन्यान्यविवरणानि सन्ति, तद् व्याख्याकाराः बहु विवरणं कुर्वन्ति। तत्सर्वं दृष्ट्वा वयं कर्तुं न शक्नुमः इति कृत्वा वयम् इदानीम् अग्रे गच्छामः। अग्रिमा कारिकां पठामः। तदनन्तरम् अहं तस्य अवतारिकां वदामि। इदानीं कारिकाम् अहम् एकवारं पठामि, भवन्तः अपि वदन्तु। तदनन्तरं नित्यत्वे कृतकत्वे वा तेषामादिर्न विद्यते। प्राणिनामिव सा चैषा व्यवस्था नित्यतोच्यते।
व्यवस्थान्यतोच्यते। पुनरेकवारं नित्यत्वे कृतकत्वे वा नित्यत्वे यत्वे कृतकत्वे कृतकत्वे वा वा तेषामादिर्न विद्यते तेषामादिर्न विद्यते। प्राणिनामिव सा चैषा प्राणिनाम् इव सा चैषा व्यवस्था नित्यतोच्यते। व्यवस्था नित्यतो व्यवस्थान्यतोच्यते। उच्यते। इदानीं वयं पश्यामः तत्र एतस्य कारिकायाः अवतारिकाम् अहं किञ्चित् वदामि। अवतारिकाम् उक्त्वा वयम् अग्रे गच्छामः। शब्दानां नित्यतां वयं स्वीकृतवन्तः। नित्यशब्दवादिनः वैयाकरणाः वयं। तत्र नित्यशब्दवादे नित्यानाम् अर्थात् तस्य एका व्यवस्था अस्ति। नित्यशब्दवादे काचित् व्यवस्था अस्ति। कारणं तत्र शब्दः नित्यः, अर्थः नित्यः, तयोः सम्बन्धः अपि नित्यः, काचित् व्यवस्था अस्ति। तेन कारणेन कार्यशब्दवादे तु किं भवति? तत्र तु अभिनवान् काश्चित् शब्दान् उत्पाद्य तेषां स्वकल्पितव्याकरणेन स्वगोष्ठीषु साधुत्वबोधनसम्भवात् कथं तत्र साधुत्वव्यवस्था स्यात् इत्यतः आह। पश्यतु किमस्ति? वैयाकरणानां नित्यशब्दवादः, तत्र काचित् व्यवस्था अस्ति। तेन कारणेन तत्र साधुत्व असाधुत्वव्यवस्थामपि वयं कल्पयितुं शक्नुमः। किमर्थमित्युक्ते तत्र काचित् व्यवस्था अस्माभिः पूर्वं कृता अस्ति। परन्तु कार्यशब्दवादे यदि शब्दः कार्यमिति यदि चिन्तयन्ति, यदि तस्मिन् पक्षे तु किमस्ति? यदा यदा उभयदापि शास्त्रं प्रवृत्तमस्ति, उभयदापि शास्त्रं प्रवृत्तमस्ति, शब्दः नित्यम् इत्यर्थेऽपि एतत् प्रवृत्तमस्ति, कार्यमित्यपि प्रवृत्तमस्ति इति संग्रहग्रन्थे प्रतिपादितमिति महाभाष्ये पस्पशान्निके पतञ्जलिना उक्तमस्ति। तर्हि कार्यशब्दवादे तु अभिनवान् काश्चित् शब्दान् उत्पाद्य कोऽपि वदति वयं पञ्चजनाः उपविशामः, पञ्चजनाः उपविश्य वयं कमपि शब्दं कुर्मः, अनन्तरं वदामः अस्माकं गणे एतस्य शब्दस्य एषः अर्थः, एतस्य शब्दस्य एषः अर्थः इति वयम् एवं कृत्वा काश्चित् शब्दान् उत्पाद्य तेषां स्वकल्पितव्याकरणेन वयमेव तत्र एकं व्याकरणं कल्पयामः। अनन्तरं तेषां शब्दानां प्रयोगः कुत्र भवति? स्वगोष्ठीषु भवति। स्वगोष्ठीषु यदि भवति तर्हि तत्र किं भवति? काश्चित् शब्दान् उत्पाद्य तेषां स्वकल्पितव्याकरणेन स्वगोष्ठीषु स्वादुत्वबोधनसम्भवात्। अनन्तरं तत्र भवन्तः तत्र साधुत्वसम्भवात्, तत्र साधुबोधनं व्याकरणमपि भवद्भिः कृतं स्यात्, तद् व्याकरणमपि भवन्तः कृत्वा तदनन्तरं भवन्तः तस्य व्यवहारमपि स्वगोष्ठीषु कुर्वन्ति, तर्हि तत्र साधुत्वबोधः भवति एव। कारणं भवन्तः परस्परं जानन्ति एतस्य शब्दस्य एषः अर्थः, एतस्य शब्दस्य एवम् अर्थबोधः इति भवन्तः जानन्ति परस्परं। तत्र काचित् साधुत्वव्यवस्था अस्ति। तर्हि भवन्तः पुनः साधुत्वव्यवस्थाविषये कथं वक्तुं शक्नोति? कारण नित्यशब्दवादेपि साधुत्वव्यवस्था अस्ति, एवम् अस्माकं दृष्ट्या कार्यशब्दवादेपि साधुत्वव्यवस्था अस्ति। अर्थात् नित्यम् अनन्तरं कार्यं, तर्हि एतयोः मध्ये कः भेदः? भवन्तः कथं वक्तुं शक्नुवन्ति? कारणं कार्यम् इति वा तद् नित्यम् इति वा तत्र कथं साधुत्वव्यवस्था स्यात्? तो व्याकरणं तेषां रुच्यनुसारं ते अपि तेषां व्याकरणनिर्माणं कुर्वन्ति। तर्हि एवं चेत् भवतां व्याकरणस्य साधुत्यव्यवस्था प्रतिपाद्यमानस्य
पाणिनीयादीनां भवतां व्याकरणागमः इति यदुच्यते तस्य किं भवति? तस्य तु दुर्गतिरेव भवति, तस्य दुर्गतिरेव भवति इति एकं मनसि विषयं मनसि विचार्य आचार्यः अग्रिमं कारिकां प्रति गतवान्। तत्र एवमस्ति। तर्हि भवतां साधुत्वव्यवस्था इति यद् भवतां व्याकरणस्य पुनः का आवश्यकता अस्ति इति विषयः। एतं विषयं मनसि निधाय आचार्यः अग्रिमकारिका उक्ता। कारिकायाः अर्थः तु अत्यन्तः सरलः। नित्यत्वे कृतकत्वे वा तेषाम् आदिः न विद्यते। प्राणिनामिव सा च एषा व्यवस्था नित्यता उच्यते। व्यवस्था नित्यता उच्यते इति व्यवस्था नित्यता उच्यते इति अर्थः। तत्र पदच्छेदः व्यवस्था प्राणिनां नित्यता, व्यवस्था नित्यता इव नित्यता उच्यते इति अस्ति। नित्यता उच्यते इति अस्ति। पुनरेकवारं तत्र पदच्छेदं पश्यामः। नित्यत्वे कृतकत्वे वा तेषाम् आदिः न विद्यते। प्राणिनाम् इव सा च एषा व्यवस्था नित्यता उच्यते। व्यवस्था नित्यता इत्यपि भवन्तः वक्तुं शक्नुवन्ति। व्यवस्था नित्यता इति अथवा व्यवस्था नित्यता उच्यते इति भिन्नमपि तत्र कर्तुं शक्यते। इति तत्र एतस्य सामान्यरूपेण तस्य श्लोकस्य किं वदामः पदच्छेदः। अन्वयप्रकारं पश्यामः। अन्वयप्रकारं दृष्ट्वा अग्रे विवरणार्थं गच्छामः। नित्यत्वे इति प्रथमं पदं। नित्यत्वे नाम शब्दः नित्यः इति पक्षे। इति नित्यत्वे इत्युक्ते शब्दनित्यत्ववादे कूटस्थनित्यता इति उच्यते। तस्य कूटस्थैः अविचालिभिः इति महाभाष्ये पस्पशान्निके तत्र उच्यते। तर्हि शब्दनित्यत्ववादे इत्यर्थः। नित्यत्वे इत्युक्ते शब्दः नित्यः इति पक्षे इति एकम्। कृतकत्वे इति अपरम्। कृतकत्वे इत्युक्ते शब्दः कार्यः इति पक्षे। शब्दस्य कार्यशब्दवादे वा इत्यर्थः। कार्यशब्दवादे अर्थः शब्दः कार्यमस्ति इति एव वदन्ति ते। कार्यमित्युक्ते नित्यं नास्ति। कार्यं नाम तस्य यस्य अन्तं भवति। कार्यं नाम उत्पत्तिः भवति। कार्यस्य उत्पत्तिः भवति। उत्पत्तिः भवति चेत् तत्र किं भवति? तस्य नाशः अपि भवति। वयं नित्यत्वं नाम अनाद्यन्तरहितमस्ति। तद्वयम् अनादिनिधनं ब्रह्म इति वयं तत्र दृष्टवन्तः। अनादि अनाद्यन्त इत्युच्यते। तद् वस्तुतः नित्यम्। कार्यं नाम तथा नास्ति। तस्य उत्पत्तिः भवति, तस्य नाशोऽपि भवति। तत् कार्यं भवति। तर्हि शब्दः कार्यम् इति पक्षे वा भवतु। कृतकत्वे वा इत्युक्ते शब्दः उत्पन्नः भवति इति। शब्दस्य उत्पत्तिः भवति इति यः पक्षः तदेव कृतकपक्षः इति। कृतकपक्षः नाम शब्दस्य उत्पत्तिः भवति इति केषाञ्चन मतम्। तर्हि एतै पक्षद्वयेपि नित्यत्वे वा भवतु, कृतकत्वे वा भवतु, नित्यपक्षे वा भवतु, यदा शब्दः कार्यः, शब्दः उत्पन्नः भवति इति पक्षे वा भवतु, तेषाम् इति यदा नित्यपक्षे शब्दानां, कृतकपक्षेपि शब्दानाम् इति। तेषाम् इत्युक्ते तेषां शब्दानां किमस्ति? आदिः न विद्यते। आदिः न विद्यते। एतत्तु सत्यमस्ति। भवन्तः वदन्ति शब्दः कार्यः इति।
नित्यपक्षे तु अस्माभिः आदिः न विद्यते इति विषये चर्चा करणीया नास्ति, कारणं तद् अस्माकं प्रबलं चिन्तनम् अस्ति। शब्दः नित्यः तत्तु स्पष्टं, तद् अनादि अस्ति। भवन्तः कार्यमिति चिन्तयन्ति, तर्हि भवन्तः वक्तुं शक्नुवन्ति वा कदा आरभ्य एकोऽपि शब्दः अस्मिन् अर्थे इदानीम् एषः प्रथमं तस्य प्रयोगं कृतवान् इति भवन्तः वक्तुं शक्नुवन्ति वा? शब्दः कार्यः, शब्दः उत्पन्नः इति वयम् अङ्गीकुर्मः, मान्यते। तर्हि घटः इति कपालद्वयसंयोगः घटः, घटः इत्यस्य अर्थं घटत्वम् इति तद्। अथवा गौः इत्युक्ते किमस्ति? सासनालाङ्गूलककुतघुरविषाणिनां सम्प्रत्ययो जायते इति पस्पशान्निके पतञ्जलिः। गौर् इत्यत्र क शब्दः इति प्रश्नः। गौर् इत्यत्र क पदार्थः? तर्हि वयं तत्र गौर् इत्यत्र क शब्दः? तर्हि अस्माभिः उक्तं येन उच्चारितेन सासनाकाङ्गूलककुतघुरविषाणिनां तर्हि भवन्तः वदन्ति सः गौशब्दः यं सम्प्रत्ययं करोति गोत्वम् इति, गोजातिं दर्शयति। तर्हि भवन्तः शब्दः कार्यः इति वदति चेत् भवन्तः एतद् वदन्तु, कदा आरभ्य गो शब्दस्य गो अर्थः प्राप्तः, कः तस्य प्रथमम् उच्चारणं कृतवान्, जानाति वा इति प्रश्नः। यदि न जानाति, अर्थात् कदा आरभ्य एतस्य कारणं किमस्ति इत्युक्ते वैयाकरणानां मीमांसकानां सिद्धान्तानुसारं शब्दः नित्यः, वैशेषिकानां सिद्धान्तानुसारं शब्दः अनित्यः। तर्हि शब्दानित्यवादिनां पक्षे अपि भवन्तः एतद् वदन्तु, कदा आरभ्य अयं शब्दः अस्मिन् अर्थे प्रयोक्तुम् आरब्धः। वक्तुं शक्नुवन्ति चेत् वयं वक्तुं शक्नुमः किम्, अस्य शब्दस्य आदिः अस्ति, आदिः अस्ति इति वयं वक्तुं शक्नुमः। परन्तु वयम् इदानीं वयं वक्तुं न शक्नुमः किं, कदा कस्य शब्दस्य कस्मिन् अर्थे प्रयोगः आरब्धः इति, केन प्रथमं केन उच्चारितः अयं शब्दः इति अस्मिन् अर्थे वयं जानीमः वा? न जानीमः। नंबर 1। नंबर 2, एषः शब्दः अस्मिन् अर्थे कदा पर्यन्तं भवेत् इति भवन्तः जानन्ति वा? अर्थात् एतस्य अन्तं भवन्तः जानन्ति वा? यदा गौः इति शब्दस्य गौ इत्यर्थे, गौ पदार्थे कदा पर्यन्तं भवेत् इति भवन्तः जानन्ति वा? तदपि न जानन्ति। तर्हि भवन्तः आदिमपि न आदौ केन प्रथमं प्रयुक्तम् इत्यपि न जानन्ति। अनन्तरं कदा एतस्य अन्तः भवति इत्यपि न जानाति। तर्हि भवन्तः कथं वक्तुं शक्नुवन्ति शब्दः कार्यः इति? यदि भवन्तः कार्यपक्षं स्वीकरोति चेदपि अस्माकम् एवम् अस्ति चिन्तनम्, एतस्मिन् पक्षद्वये अपि किमस्ति, नित्यत्वे वा भवति कृतकत्वे वा इति पक्षेपि किं भवति, तेषां शब्दानाम् आदिः न विद्यते इति अस्माकं पक्षः। आदिः नास्ति। आदिः अस्ति चेत् वदतु, एतस्य शब्दस्य अस्मात् कालात् आरभ्य एतस्य प्रयोगः अस्ति, एषः पुरुषः एतस्य प्रथमप्रयोक्ता, अनन्तरम् एषः एतावत् कालपर्यन्तं प्रवर्तेत, तदनन्तरम् एषः शब्दः न भवति। तथा वक्तुं शक्नोति वा? तथा वक्तुं न शक्नोति। तथा वक्तुं न शक्नोति चेत् भवन्तः कथं वक्तुं शक्नोति एतस्य? तर्हि अस्माकं पक्षः प्रमाणम् एतदस्ति, नित्यत्वे वा भवतु, नित्यत्वे कृतकत्वे वा भवतु, तेषां शब्दानां, केषां शब्दानां, शब्दनित्यवादिनां शब्दानां वा कृतकवादिनां शब्दानां वा भवतु, आदिः न विद्यते। वयम् आदिं दर्शयितुं न शक्नुमः, आदिः न विद्यते। पुनः अग्रे आदिः न विद्यते। एतावत्पर्यन्तम् एकः अन्वयः जातः। नित्यत्वे कृतकत्वे वा
इति नित्यत्वे वा नित्यत्वे कृतकत्वे वा इति पक्षेऽपि तेषाम् आदिः न विद्यते। सा च एषा अर्थात् शब्दस्य एषा सा च एषा व्यवस्था अर्थात् शब्दानां नित्यशब्दानां वा भवतु भवन्तः नित्यवादिनां पक्षे शब्दानां वा भवतु शब्दस्य नित्यानित्यत्व रूपेण या व्यवस्था अस्ति या अवस्था अस्ति तद् नित्यवादिनां पक्षे नित्यमिति अनित्यवादिनां कार्यवादिनां पक्षे अनित्यमिति नित्यानित्य व्यवस्था अस्ति खलु अवस्था अस्ति खलु तद् वस्तुतः कथमस्ति इत्युक्ते तस्य शास्त्रे वदति व्यवस्था प्राणिनां नित्यता इव भवति। तर्हि प्राणिनां नित्यता इव भवति। प्राणिनामिव सा जैषा व्यवस्था नित्यता उच्यते इति। प्राणिनामिव सा नित्या एवं व्यवस्था नित्यता उच्यते इति उक्तम्। अतः व्यवस्था प्राणिनामिव नित्यता अस्ति। तद् कथं भवति इत्युक्ते पश्यतु तत्र एवमस्ति येषां जन्म भवति तेषां मरणमपि भवति। जननमस्ति चेत् मरणं भवत्येव तत्र संशयः एव नास्ति। तस्मिन् विषये संशयः एव नास्ति। परन्तु भवन्तः एतद् वक्तुं शक्नुवन्ति वा कश्चित् प्राणिः कदा प्रथमतया जातः इति वयं वक्तुं शक्नुमः वा? तद् वक्तुं वयं न शक्नुमः। यदा गौः प्रथमगौ कदा अभवत् वक्तुं शक्नोति वा? तस्य कोऽपि एवं वयं सूचयितुम् अस्माकं हस्ते किमपि अस्ति वा? कस्मिन् काले कस्मिन् समये कस्मिन् प्रदेशे एषः प्राणिविशेषः जातः इति वयं वक्तुं शक्नुमः वा? न वक्तुं शक्यते। एवमेव वक्तुं न शक्यते इव एतस्य प्राणिनः पुनर्जन्म न भवति कदापि इति तस्य अन्तं कदा भवति इति वयं वक्तुं शक्नुमः। यदा भूप्रदेशात् गौ इति जातिः इतः परं न भवेत्, अन्तिमगौ अपि पुनर्जन्म न भवति इति। पुनः तादृश प्राणिविशेषः न भवति भूलोके। तथा भवन्तः वक्तुं शक्नुवन्ति वा? तदपि न। एकं दिनं निष्कास्य एतस्मिन् दिने इतः परं भूमण्डले एषः प्राणिविशेषः न जन्म प्राप्नोति इति वक्तुं शक्नोति वा? न शक्यते। तर्हि एवं कदा आदिः अभवत् इत्यपि वक्तुं वयं न शक्नुमः। कदा अन्तः भवति इत्यपि वयं वक्तुं न शक्नुमः। तर्हि वस्तुतः एते प्राणिनः अनित्याः सन्ति चेदपि तस्य अनाद्यनन्तत्वम् अस्ति। एते प्राणिनः अनित्याः वयं जानीमः। परन्तु एते प्राणिनः अनित्याः सन्ति चेदपि एतेषाम् अनादित्वमपि अस्ति अनन्तत्वमपि अस्ति। अनन्तत्वमपि अस्ति। तेन किं भवति? नित्यं नास्ति चेदपि अनाद्यनन्तत्वं यथा अस्ति सा तत्र काचित् नित्यता अस्ति। यदि अनादि अनन्तरम् अनन्तम् इति भवन्तः वदन्ति चेत् तत्र काचित् किं भवति? नित्यता अस्ति। सा नित्यता किं भवति? एक व्यवस्था नित्यता अथवा व्यावहारिक नित्यता इत्युच्यते। तर्हि नित्यता इति तु किं भवति? शब्द नित्यवादिनामपि पक्षे नित्यता तु भवत्येव, कृतकानां पक्षे अपि नित्यता काचित् भवत्येव। सा नित्यता यदा पश्यतु सा व्यवस्था प्राणिनां नित्यता इव भवति इति अस्माभिः क्रियापदं करणीयं भवति। अथवा सा व्यवस्था तद् एकविधं विवरणमस्ति। तद् अन्यथा वयम् एवं कर्तुमः। सा च एषा प्राणिनामिव व्यवस्था नित्यता उच्यते। अर्थात् अन्यथा व्यवस्था नित्यता इत्यपि वयं वक्तुं शक्नुमः। व्यवस्था नित्यता इति। एवं
एवं एवं किं वदामः व्यवहारप्रवाहः इति अनादितया तत्र किं भवति एवं चायं साधुः अयम् असाधुः इति व्यवहारप्रवाहस्य किं भवति व्यवहारप्रवाहस्य अनादितया न अभिनवान् शब्दान् उत्पाद्य तेषां साधुत्वबोधनं किं शक्यं भवति इति तस्मात् साधुत्वव्यवस्था निर्विवादेति भावः इति अर्थात् तत्र साधुत्वव्यवस्था निर्विवादः अस्ति अर्थात् तत्र किं भवति तत्र उभयपक्षेपि काचित् नित्यता अस्ति तेन कारणेन भवन्तः यदा पूर्वमुक्तवन्तः किम् अभिनवान् शब्दान् उत्पाद्य तेषां किमपि व्याकरणं कृत्वा स्वगोष्ठीषु प्रयुज्य इति यत्किमपि भवन्तः वदन्ति तेन व्याकरणशास्त्रस्य दुर्गतिः भवति इति भवन्तः यद् वदन्ति तन्न भवति तत्र कापि हानिः नास्ति तद्व्यवस्था नित्यता इति वद् सर्वत्र काचित् किं भवति काचित् नित्यता तु अस्त्येव तर्हि सा च एषा किं भवति एषा तर्हि एषा या व्यवस्था अस्ति सा व्यवस्था अस्ति व्यवस्था नित्यता इत्युच्यते तदापि एषा व्यवस्था प्राणिनाम् इव भवति इति अहम् एकप्रकारेण अन्वयं कृतवान् अन्यप्रकारेण तु सा एषा नित्यता अर्थात् का नित्यता प्राणिनां या नित्यता भवति सा नित्यता व्यवस्था नित्यता इति उच्यते अथवा व्यवस्था नित्यतायाः अपरः शब्दः अस्ति प्रवाह नित्यता इत्युच्यते तस्य अपरः शब्दः प्रवाह नित्यता इति वदति प्रवाह नित्यता इति किमस्ति किं प्रवाह नित्यता नाम व्यवस्था नित्यता पूर्वं मया प्रतिपादिता या नित्यता कारणं कदाचित् एक गौ कदा तस्य प्रथमजन्म अभवत् अनन्तरं कदा तस्य अन्तिमं भवति एवं कदा एकः नवीनः भवन्तः कार्यम् इति वदन्ति आरम्भः जातः कदा भवन्तः तस्य अन्तं भवति इति वक्तुं न शक्यते तर्हि तत्रापि अनादि अनन्तत्वम् अस्ति एव तेन कारणेन तत्र या नित्यता अस्ति सा नित्यता अस्ति प्रवाह नित्यता अथवा व्यवस्था नित्यता तत्रापि किं नास्ति तदुक्तं भाष्ये तदपि नित्यं यस्मिन् तत्त्वं न विहन्यते इति तत्र तदवृत्तिधर्मो न विहन्यते तत्र सः यः धर्मः तत्र भवति सः धर्मः तत् त्यक्त्वा न गच्छति तद्वृत्तिधर्मः न विहन्यते अर्थात् यदा भवन्तः कृतकमिति वदति चेदपि तत्र कश्चन धर्मः भवति खलु सः धर्मः तु एवं न गच्छन्ति तत् तेन सह तिष्ठति एव अन्तपर्यन्तं तद् वयं न जानीमः तेन कारणेन सा नित्यता प्रवाह नित्यता अथवा व्यवस्था नित्यता इति प्रतिपाद्यते तेन सर्वत्र नित्यता अस्ति इति कृत्वा व्याकरणशास्त्रस्य कापि दुर्गतिः न भवति इति एतस्य आशयः